नाथपादुकासहस्रं पद्धति 7 अभिषेकपद्धतिः अनुष्टुप् पाहि नः पादुके यस्य विधास्यन्नभिषेचनम् आभिषेचनिकं भाण्डं चक्रे रामः प्रदक्षिणम् रथोद्धता राघवस्य चरणौ पदावनि प्रेक्षितुं त्वदभिषेकमीशतुः आभिषेचनिकभाण्डसन्निधौ यत्प्रदक्षिणगतिशनैर्ययौ उपजाति मूर्धाभिषिक्तैर्नियमेन वाह्यौ विचिन्त्य नूनं रघुनाथपादौ रत्नासनस्थां मणिपादुके त्वां रामानुजन्मा भरतोऽभ्यषिञ्चत् भ्रातुर्नियोगेऽप्यनिवर्तमानं राज्याभिषेकं च परित्यजन्तं रामानुजौ तौ ननु पारतन्त्र्यादुभावुभाभ्यां भवती जिगाय निवेश्य रङ्गेश्वरपादरक्षे भद्रासने सादरमभ्यषिञ्चत् वशी वसिष्ठो मनुवंशजानां महीक्षितां वंशपुरोहितस्त्वाम् कृताभिषेका भवती यथावत् रङ्गेशपादावनिरत्नपीठे गङ्गानिपादस्नपिदां सुमेरोरधित्यका भूमिमधश्चकार वसिष्ठमुख्यैर्विहिताभिषेकां राज्यासने रामनिवेशयोग्ये तुष्टाव रङ्गेश्वरपादरक्षे प्राचेतसस्त्वां प्रथमकवीनाम् इन्द्रवज्र रक्षोवधार्थं मणिपादरक्षे रामात्मनो रङ्गपदेः प्रवासे रक्षोपकाराद्भवती विदेने राजन्वदीं कोसलराजधानीम् उपजाति प्राप्ताभिषेकामणिपादरक्षे प्रतापमुग्रं प्रतिपद्यमाना शशासपृथ्वीं भवती यथावत् साकेतसिंहासनसार्वभौमी दशाननादीन्मणिपादरक्षे जिगीषदो दाशरथेर्वियोगाद् जादोपतापात् त्वयि सम्प्रयुक्तैस्तीर्थोदकैरुच्छ्वसिता धरित्री वसन्ततिलकम् अध्यासितं मनुमुखैः क्रमशो नरेन्द्रैरारोप्य देवि भवतीं तपनीयपीठं राज्याभिषेकमनखं मणिपादरक्षे रामोचितं तव वशं भरतो वितेने स्नेहेन देवि भवतीं विषयेऽभिषिञ्चन् द्विसप्तसङ्ख्यभुवनोदरदीपरेखां जातं रघुद्वहदिवाकरविप्रयोगादण्डं समिश्रमहरद्भरतः प्रजानाम् हस्तापचयपुरुषार्थफलप्रसूदेर्मूलं पदावनिमुकुन्दमहीरुहस्त्वं छायाविशेषमधिशद्यदसौ प्रजानामावर्जितैस्त्वयि शुभैरभिषेकतोयैः अह्नाय रामविरहात् परिखिन्नवृत्तेराश्वासनाय भवती मणिपादरक्षे
तीर्थाभिषेकमपदिश्य वसुन्धरायाश्चक्रे तदा समुचितं शिशिरोपचारम् मालिन्यमाश्रितवती मणिपादरक्षे पङ्गेन केकयसुधा कलहोद्धितेन शुद्धिं परामभिजगाम वसुन्धरेयं त्वत्तः क्षणान्निपदितैरभिषेकतोयैः आवर्जितं मुनिगणेन जगद्विभूत्यै तोयं पदावनि तदा त्वयि मन्त्रभूतं मूलावसेकसलिलं निगमद्रुमाणां शापोदकं च समभूत्क्षणदाचराणां विप्रोषिते रघुपदौ भवती यथार्हं मान्ये पदे स्थितिमती मनुवंशजानाम् आत्मन्यथर्वनिपुणैः प्रहितैः प्रजानामश्रूण्यपास्यदभिषेकजलप्रवाहैः प्रायो विशोषितरसा पदिविप्रयोगात् पर्याकुलीकृतसमुद्रपयोधरा गौः अम्बत्वदीयमभिषेकजलं पिबन्ती धेनुर्बभूव जगदां धनधान्यदोग्ध्री वृत्ते यथावदभिषेकविधौ बभासे पश्चात्तवाम्ब भरतेन धृतः किरीटः आकस्मिकस्वकुलविप्लवशान्तिहर्षात् प्राप्तस्त्विषामिव पदिर्मणिपादुके त्वां वसन्तमालिका मनुवंशपुरोहितेन मन्त्रैरभिमन्त्र्य त्वयि पादुके प्रयुक्तम् अभिषेकजलं क्षणेन राज्ञां शमयामास समुद्धितान् प्रतापान् पादपादुपहृदा रघुद्वहादालवालमिव पीठमाश्रिता अभ्यषेचि भवती तपोधनैः पारिजातलतिकेव पादुके मालिनी अलघुभिरभिषेकव्यापृतैरम्बुभिस्ते दिनकरकुलदैन्यं पादुके क्षालयिष्यन् स खलु कमलयोने सूनुराधत्तमन्त्रेष्वधिकनियमयोगां शक्तिमाधर्वणेषु दिनकरकुलजानां देवि पृथ्वीपतीनां निरुपधिमधिकारं प्राप्नुवत्यां भवत्याम् अजनिषदसमस्ताः पादुके तावकीनस्नपनसलिलयोगान्निम्नगास्तुङ्गभद्राः तव विधिवधुपात्ये सार्वभौमाभिषेके भरदसमयविद्भिः पादुके मन्त्रिमुख्यैः त्वदवधि निजकर्मस्थायिनीनां प्रजानां प्रथमयुगविशेषा प्रादुरासन्विचित्राः अवसितरिपुशब्दा नन्वभूस्त्वं तदानीं रघुपतिपदरक्षे लब्धराज्याभिषेका चलितभुजलतानां चामरग्राहिणीनां मणिवलयनिनादैर्मेदुरान्मन्त्रघोषान् समुचितमभिषेकं पादुके प्राप्नुवत्यां त्वयि विनिपतितानां देवि तीर्थोदकानां ध्वनिरनुगतमन्त्रसीददां कोसलानां शमयितुमलमासीत् सङ्कुलानार्तनादान् दिविषदनुविधेयं देवि राज्याभिषेकं भरत इव यदि त्वं पादुके नान्वमंस्थाः
कथमिव रघुवीरकल्पयेदल्पयत्नस्त्रिचतुरशरपातैस्तादृशं देवकार्यं कतिचन पदपद्मस्पर्शसौख्यं त्यजन्ती व्रतमधुलमधास्त्वं वत्सरान् सावधाना रघुपतिपदरक्षे राक्षसैस्त्रासितानां रणरणकविमुक्तं येन राज्यं सुराणां शिखरिणि अथर्वोपज्ञं ते विधिवदभिषेकं विदधतां वसिष्ठादीनामप्युपचितचमत्कारभरया त्वदास्थान्यारङ्गक्षितिरमणपादावनि तदा लकीयस्यो जादा रघुपरिषदाहो पुरुषिकाः गीति अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वं क्व वा विशेषः क्षमासमेतानाम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अभिषेकपद्धतिः सप्तमी। ओम्।